अस्तु। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्तु, सर्वेभ्यो स्वागतम् अस्मिन् वर्गे। अद्य वयम् अस्माकं सन्धिपठनम् अनुवर्तयामहे। गतकक्षायां संहिता का इति चर्चिता आसीत्, तस्मात् वयम् अनुवर्तयामहे। अहं स्क्रीन् शेर् करोमि। अस्तु, तस्मात् पूर्वम् अहं प्रष्टुम् इच्छामि। अस्तु, कः वा का वक्तुम् इच्छति? संहिता नाम किम्? संहिता इत्युक्ते किम्? गतकक्षायां एकनिमिषम्। गतकक्षायां वयं सन्धिपठनं आरब्धवन्तः। तत्र एतां कारिकां दृष्टवन्तः। संहितैकपदे नित्या, नित्या धातुपसर्गयोः, नित्या समासे, वाक्ये तु सा विवक्षाम् अपेक्षते इति। अस्तु, कः अत्र संहिता? संहिता इति संहिता एकपदे नित्या, संहिता धातुपसर्गयोः नित्या, संहिता समासे नित्या, परन्तु वाक्ये संहिता विवक्षाम् अपेक्षते इति वयं दृष्टवन्तः। अस्तु, संहिता नाम किम्? कः वा का वक्तुम् इच्छति? अतिसामीप्यं। कयोः सामीप्यं? केषां सामीप्यं? शब्दयोः, अक्षरयोः, अक्षरयोः। अस्तु, संहिता इस् अ प्योर्ली ग्रामेटिकल टर्म। संहिता इत्यस्य ग्रामेटिकल डेफिनेशन अस्ति परसन्निकर्षसंहिता इति। अस्तु, तत्सर्वम् इदानीं मास्तु, परन्तु परसन्निकर्षः इत्युक्ते, परः इत्युक्ते मोस्ट, सन्निकर्षः इत्युक्ते क्लोस्, सामीप्यम् इति। अत्यन्तं सामीप्यं नाम संहिता इति उच्यते। दट् मीन्स् कयोः अत्यन्तं सामीप्यं? वर्णयोः, अक्षरयोः सामीप्यं, परसामीप्यं संहिता इति उच्यते। The closeness of when two letters are so close that there is no that nothing is between them, there is no pause or anything between them, they are said to be in samhita iti uchyate. So for example, samhita, when does samhita what are examples of samhita? संहिता एकपदे नित्या अस्ति। नित्या इत्युक्ते सर्वदा, always, compulsorily इति अर्थः। इदानीम् एकं किमपि पदं स्वीकुर्मः। किमपि अत्र किमत्र पर्याप्तम् इति पदं स्वीकुर्मः। अत्र
बहवः वर्णाः सन्ति, there are many letters अथवा अक्षराः सन्ति, अक्षराणि सन्ति, बहूनि अक्षराणि सन्ति, अत्र पर्याप्तम् इति स्वीकुर्मः चेत् अत्र एवं किमपि अभवत्, पर्याप्तम् इति अत्र एकमेव पदमस्ति, पर्याप्तम् इस् अ सिंगल वर्ड, so each consecutive pair of letters are in samhita, they are तयोः संहिता अस्ति इति उच्यते, तयोः संहिता संज्ञा इति उच्यते, अस्तु संज्ञा इदानीं मास्तु, so pa ip and a are in samhita, meaning they are so close together that there is nothing between them, not even a pause iti artha. Tada tatha ha ir yi etat sarvam, every consecutive pair of letters is in samhita, always in a padam meaning a single word, they are always in samhita iti tatparyam. Astu anantaram nitya dhatupasargayoho iti, when we take a dhatu plus some upasarga, now we saw that vi plus mri iti kimapi, vismarami, vi plus marami vismarami iti. Now this marami is a padam, vi is a upasarga, astu dhatu and upasarga. Now again, when this becomes a single padam, or when these two combine, dhatu upasargayoho yojanena vismarami ityatrapi samhita bhavati ityukte, this ikara that is ending with ending the v and the sakara that is starting smarami, tayoho samhita bhavati iti artha. So again, they are so close to each other, avyavahitaha, they are inseparable, there's nothing between them, uninterrupted iti artha. So this ikara that the v ends with and the sakara that the smarami starts with are in samhita, as also every other pair of letters in this. Idanim v ityatrapi vakaraha ikaraha tayoho samhita asti iti uchyate. Astu तृतीयः अंशः अस्ति नित्या समासे, नित्या समासे. So it means in a samasa you are joining multiple padam into a single padam. Ramaha cha lakshmanaha cha rama lakshmanau iti asti, tatha ramasya ayanam ramayanam iti asti. Now even though a word like rama lakshmanau is made up originally of two padam, ramaha cha lakshmanaha cha, yada tayoho madhye samasaha bhavati tarhi sarvesham api varnanam samhita bhavati ityukte, when you say rama lakshmanau, अत्र राम इत्यत्र रकारः आकारः मकारः अकारः तयोः तेषां संहिता भवति. अनन्तरं रामलक्ष्मण, तत्र यत्र राम इति शब्दस्य अन्ते अकारः अस्ति, लक्ष्मणस्य इत्यस्य शब्दे आदौ लकारः अस्ति, लकारः अस्ति, तयोः अपि संहिता भवति इत्युक्ते they are also inseparably close, rama lakshmanau iti. Tadanantaram lakarasya akarah, then the ikshma, ik, ish, im, now etat sarvam, so every pair of letters has the samhita also. Astu idanim
अन्तिमं भागमस्ति वाक्ये संहिता विवक्षाम् अपेक्षते. सो परन्तु अत्र सर्वेषु स्थलेषु संहिता नित्या भवति, अनिवार्या, इट हैज टू बी दैट, देयर इज नो ऑप्शन. परन्तु वाक्ये संहिता विवक्षाम् अपेक्षते. इट मीन्स द संहिता requires the intent of the speaker. अपेक्षते अत्र क्रिया संहिता इत्यस्मिन् वाक्ये कर्ता अस्ति. The संहिता requires the विवक्षा. विवक्षा इत्युक्ते इच्छा, वक्तुः इच्छा इति उच्यते. So वक्तुः इत्युक्ते यः वदति तस्य इच्छा अपेक्षते इति अर्थः. So vakya, in a sentence, the samhita depends on whether the speaker wants it or not. Idanim aham harihi asti iti mandam vadami. Harihi asti. Tatra I do not want there to be samhita. So I am saying harihi asti iti. There is a gap between the visarga and the a. अतः संहिता नास्ति. यतः अहं संहितां न विवक्षामि. I don't intend the samhita. I am the vakta. I don't intend the samhita, so I can optionally have the samhita or not have it. If I want the samhita, I can combine it and say astu atra harihi asti astu griham asti iti chintayamaha. Griham asti iti kimapi. Griham asti. If I want there to be samhita, I can say griham asti. I can leave no space between the makara and akara when I say it. Parantu yadi samhita na vivakshyate tarhi aham vaktum shaknomi griham asti. I can give a pause between the two. It is left to me whether I want the samhita or not. Astu va? Etavat paryantam spashtam atra prashnaha santi va? Vivaksha samhita ityasmin vishaye prashnaha santi va? Astu. Tarhi vayam agre gacchamaha. Now, why at all this concept of samhita is being discussed? What is the relation of samhita to sandhi? Sandhi is the concept that we want to study now. What does samhita have to do for sandhi? Iti prashnaha udeti. Tatra uttaram asti samhita asti ched eva sandhi bhavitum arhati. Only when samhita is there can sandhi take place. If a sandhi can take place, I'm not saying always there is a sandhi that has to happen. Parantu samhita is a prerequisite for sandhi. Iti chintayitum shaknuma. Samhita asti chet eva sandhihi jayate, sandhihi bhavati. Iti. Astu. Parantu samhitayam satyamapi sandhihi na bhavet. Even in spite of samhita, there may not be a sandhi. Tada anyaha vishayaha. Idani griham asti ityatra yadi aham samhita ya vadami ityukte griham asti iti aham vadami chet tatra makara akarayoho samhita asti. Parantu tatra sandhihi nasti. There is no sandhihi here. We will see later what is a sandhi. Parantu atra sandhihi nasti. Griham asti. Tatra samhita asti, parantu sandhihi nasti. But whenever there is a sandhi, there has to be samhita. For sandhi to take place, the prerequisite is samhita needs to be there. Astu va? Astu. Atra agre gacchamaha. Idanim samhita and sandhi we have connected. Now let us look at what is a sandhi. When does sandhi
यन्तविषये तत्र सन्धिः अस्फुटं भवति। अस्तु एतदर्थम् अस्तु प्रथमं वयं संहिता इत्यस्मिन् विषये कांश्चन अभ्यासान् कुर्मः। अत्र अभ्यासाः सन्ति। अत्र सौम्या महोदयायाः लघुसिद्धान्तकौमुदी कक्षायाम् एतानि दृश्यानि दर्शितानि आसन्। तान्येव पुनः अत्र उपयोगं करोमि। अत्र पश्यन्तु। सन्धिः नाम किम्? सन्धिः नाम किम् इत्युक्ते संहितायां सत्यां वर्णविकारः। अस्तु, दिस् इस् यूसेज् आफ् सति सप्तमी। चिन्ता मास्तु, यदि भवन्तः अवगन्तुं न शक्नुवन्ति अहं सुलभेन वाक्येन वदामि। संहिता अस्ति, संहिता अस्ति तस्मिन् सन्दर्भे यत्र वर्णविकारः अस्ति तस्य नाम सन्धिः इति। अत्र पश्यन्तु, गृहम् अस्ति, अस्माकम् उदाहरणं गृहम् अस्ति, गृहम् अस्ति इति लेखितुं शक्नुमः। अत्र अस्तु, कः सजीव महोदय भवान् अस्ति, नमस्कारः। भवान् कृपया वदतु, गृहम् अस्ति, गृहम् अस्ति इत्यत्र संहिता अस्ति वा न वा? अत्र संहिता अस्ति, संहिता अस्ति। संहिता अस्ति, गृहम् अस्ति इत्यत्र संहिता अस्ति। अत्र देयर इज नो इंटरप्शन, गृहम् अस्ति इति संहिता अस्ति। परन्तु सन्धिः अस्ति वा इति ऊहां करोति वा भवान्? सन्धिः नास्ति अत्र। उत्तमं, सन्धिः नास्ति अत्र। अस्तु, उत्तमं सजी महोदय, धन्यवादः। अस्तु, किमर्थं सन्धिः नास्ति इत्युक्ते वर्णविकारः नास्ति। वर्णविकारः नाम वर्णयोः किमपि परिवर्तनं, there should be some kind of manipulation of the अक्षर। परन्तु गृहमस्ति इत्यत्र अत्रापि समानं, संहितायां सत्यामपि समानमेव। there is no real change in the वर्ण। अतः सन्धिः नास्ति, परन्तु संहिता अस्ति। अस्तु, अग्रे गच्छामः। इदानीं अत्र इदानीं कः? राम महोदय, नमस्कारः। भवान् वदति वा अत्र गृहं गच्छ इत्यत्र गृहं गच्छ इति लिखितमस्ति। अत्र संहिता अस्ति वा सन्धिः अस्ति वा, अथवा द्वौ अपि स्तः वा? संहिता निश्चयेन अस्ति, सन्धिः अपि अस्ति। अत्र मकारस्य परिवर्तनं अभवत्, अतः अत्र सन्धिः अपि अस्ति। उत्तमम्, उत्तमम्। अत्र संहिता अस्ति। गृहं गच्छ इत्यत्र we don't give a pause between the im and ga, and we say it continuously. अतः तत्र संहिता अस्ति एव। सन्धिः अपि अस्ति, अत्र मकारस्य अनुस्वारः अभवत् इति कृत्वा सन्धिः अस्ति। there is some kind of change of the varna। अतः वर्णविकारः अस्ति, सन्धिः अस्ति इति। अस्तु, अत्र प्रश्नाः सन्ति वा? एकः एव। अतः प्रकृतिभावः अस्ति चेत् अत्र सन्धिः नास्ति इति एव वक्तव्यं वा? अस्तु, तत् विषये वयम् अग्रे पश्यामः। उत्तमः प्रश्नः, अग्रे पश्यामः। अस्तु अस्तु, इदानीं चिन्ता मास्तु। प्रकृतिभावः नाम किम् इति सर्वम् इदानीं चिन्ता मास्तु, परन्तु अग्रे वयं ज्ञास्यामः राम महोदयस्य प्रश्नः कः इति। अग्रे गच्छामः।
इदानीं अस्तु अत्र सन्धिः वर्णकार्यं न तु पदकार्यं. So it is not a combination of pada, it is a combination of varna. Combination अथवा किमपि तत्र विकारः, manipulation of varna, not of the pada. अस्तु वयं दृष्टवन्तः. अस्तु अत्र पश्यन्तु. एकस्य पदस्य अन्तः तत् अहम् एकम् उदाहरणम् अन्विष्टवान् पूर्वस्यां कक्षायां, परन्तु न प्राप्तवान्. एतद् एकम् उत्तमम् उदाहरणम् अस्ति. पौ अकः पावकः इति. अत्र पावकः नाम एकमेव पदम् अस्ति, परन्तु तत्र कारिका किम् उच्यते, कारिकया किम् उच्यते, संहिता एकपदे नित्या इति आसीत्. So the samhita, when you are talking about in between a single pada, sarvada bhavati eva iti artah. Atah atra pau akaha pavakaha iti. So the pavakaha is a single word. Atah sarvada samhita bhavet eva iti. Pau akaha pavakaha. Atra Pashyantu, you cannot say, oh, I have pau, I have akaha. It is my intention, my vivaksha, whether I want to have samhita or not. Tata nasti. Ekapade nitya bhavati iti. Tatre ekam udaharanam asti. Pau akaha pavakaha iti. Astu. Asmin drishya. So in this slide, this is shown in a different context. What she means is, you can have... महोदय कृपया पुनरेकवारं एतद् विषये. पौ अकः. पौ अकः. इदानीं पौ इति इट् इस् पौ पवने इति फार् प्यूरिफिकेशन् इति धातुः अस्ति. धातुः इव किमपि अस्ति. And akaha is a pratyaya. When you combine the dhatu and the pratyaya, it forms a single word. The single word is pavakaha. Atra kim uchyate nama samhita ekapade nitya. So this pavakaha is a ekapada. Ataha samhita nityam bhavati. Samhita ekapade nitya iti uchyate. So you compulsorily have to join pau akaha into pavakaha iti, because this is a single word. This akaha is a pratyaya, it is not a padam on its own. So you cannot say vakye vivaksham apekshate and optionally say pau akaha. You have to join it and say pavakaha. So the samhita is compulsorily there iti tatparyam. Parantu atra atrapi samanah eva sandhihi. So the sandhi is the same. Pau akaha pavakaha. Tau atra tavatra. Parantu atra binnayoho padayoho madhya. So here the samhita is vakye samhita vivaksham apekshate. It falls under this case. So atra you can either have it as tau atra. So the samhita is not compulsory because tau is an independent padam and atra is another independent padam. So vakye, so this can be thought of as a vakyam. Tau atrastaha. They both are here. Kimapi. Tau atra tavatra. Parantu tavatra athava tau atra ityapi aham vaktum shaknomi iti. So this falls under the vakye samhita vivaksham apekshate iti ityasmin sandarbhe apatati. Sajeev Mahoday, bhavan avagachati va? Avagachati Mahodaya, parantu katham ज्ञातुं शक्नोति kutra. So is it because pau and akaha by separately they are not, doesn't make any they don't have any meaning,
versus thou and atra, they separately they can stand by itself, and there's meaning to those words. Is that why one is allowed and one is not allowed? सत्यम्. इदानीं पश्यतु, कुर्वन्ति इति क्रिया पदमस्ति किल. कुर्वन्ति is actually a combination of kuru and anti. But these two individually make no sense. This is just a grammatical manipulation to get the final form, kurvanti. So, like you're saying, these two are simply particles. They don't have meaning on their own. So, they fall into this case, samhita ekapade nitya. Tatra sannivishtaha bhavati. Ataha kurvanti iti we have to do. There is no option for us. Samhita asti eva, nitya asti. Api cha sandhihi api asti atra. So we have to do it and make it one word. Parantu, that same sandhi is also applicable here. Madhu plus asti. Parantu, atra vikalpaha asti. If we want to say madhu asti, tatra aham madhu asti iti vadami. I do not compulsorily need to combine this. Parantu yatra mama vivakshayam samhita asti, yadi aham jhatiti vaktum shigram vaktum ichchami madhvasti iti, tatra samhita asti sandhihi api asti iti parinamah. Astu va? Yeah, astu mahodaya, dhanyavadah. Mahodaya, anti ekah pratyayah va? Anti ekah pratyayah, tinganta pratyayah iti. अत्र अस्ति सन्ति अन्ति एकनिमिषम्. अत्र अस्ति तिप्तस्ति सिप्तस्त मिप्पस्मस् इति. These are the pratyayas for lat lakara. Astu, sarveshamaphi lakaranam ete eva pratyayah, parantu especially for lat lakara, this ti, taha, anti. There's another sutra that says jon taha kimapi, so the ja becomes inta. So this inti is a pratyaya. All of these are the pratyayas for forming the lakara rupani. Idanim pashyati chete patanti iti chintayamah. Patanti nama tatra gatva drashtum shaknumah. Atra pashya atra jontah ityanena sutrena pat anti pat anti patanti iti agachati. So here the role of samhita is it is compulsorily there. So you cannot say, oh, I will just stop somewhere here. So I will just say pat up anti instead of saying patanti. Ramaha patanti. I cannot say Ramaha. I will say Ramaha pat up anti kimapi. Parantu tatha mastu. You cannot do like that because samhita nitya bhavati. Ataha sandhihi api bhavati eva iti. Ataha patanti is the final form that you have to use. Astu. Idanim agre gachamah. Atra sandhihi nama vikaraha varna vikaraha iti drishtavantaha. Parantu vikaraha nama kim? What are the cases, types of vikaraha? Ke vikaraha bhavitum arhanti iti chete vikaratrayam asti. Vikaratrayam asti. Pratamaha vikaraha asti adeshaha. Adeshaha nama substitution. Dvitiyaha agamaha. Agamaha nama insertion. Literally coming in of some other letter. Tritiyaha vikaraha asti lopaha. Lopaha nama tasya adarshanam. Its disappearance of a varna is called lopaha. So these are the three types of sandhi vikaraha.
वर्णविकारः इति वदामः परन्तु वर्णयोः कथं विकारः इति तत्र वर्णानां कथं विकारः इति चेत् आदेशः आगमः वा लोपः इति अंशत्रयम् अस्ति. Now we will look at examples of each. अत्र आदेशः नाम substitution. आदेशः नाम substitution इति. तत्र अस्तु वयं the classical example of adesha is yan sandhihi iti. अस्तु एतत् सर्वं न स्मर्यते चेत् चिन्ता नास्ति, वयम् इदानीं कुर्मः. अस्तु अत्र यदि प्लस अपि यद्यपि, यदि प्लस अपि अत्र पश्यन्तु, यदि प्लस अपि यद् इ प्लस अ इ. अत्र यद् य अ इ इति अभवत्. एकनिमिषम्, अहम् इतोपि बृहतीकरोमि. अत्र यदि प्लस अपि यद्यपि यद् इ अपि अत्र इकारस्य यकारादेशः यकार आदेशः अभवत्. So the e became yakara. अत्र आदेशः इति उच्यते. आदेशः इति उच्यते. तदा एव आगमः आगमः किम् उदाहरणं भवेत्? किमपि सन् अस्ति इति चिन्तयतु. किमपि सन् अस्ति. अस्तु, पठन् अस्ति, सः पठन् अस्ति इति चिन्तयतु. अत्र पठन् अस्ति इति वदामः. पठन् अस्ति इति वदामः. अत्र पठन् अस्ति. किम् अभवत् इदानीम्? अनयोः मध्ये द्वितीयः नकारः आगतः. This new nakara came in, was introduced. एतस्य नाम आगमः इति उच्यते. आगमः नाम introduction, coming in of new letter. पठन् अस्ति, पठन् अस्ति इत्यत्र नकारद्वयं दृश्यते. अस्तु, लोपः. लोपः किम् उदाहरणं भवति? famous example, hari iha किमपि. Now by a combination of several sandhis, tatra lopa shakalyasya kimapi, it finally becomes hara iha iti. Hare iha, hare iha, hare iha becomes hara iha iti. Atra किम् अभवत्? एकारस्य लोपः अभवत्. एकारस्य लोपः. तत्र एकारः गतः, तस्य लोपः अभवत्. अतः हरयिह इति किमपि भवति. अत्र प्रायः अन्यत् उदाहरणं दर्श्यते. आदेशः नाम रमेश. अस्तु, आदेशः
आगमः सन्नच्युतः इत्यत्र नकार आगमः अत्र उदाहरणानि लोपः हर एहि अस्तु हर एहि इत्यत्र यकारस्य लोपः अतः हर एहि इति यकारस्य लोपः अत्र लोपः इति so this is the third type of विकारः विकारस्य तृतीयः प्रकारः अस्ति लोपः अतः आदेशः आगमः लोपः इति त्रिधा भवति त्रिधा विकारकार्यं भवति इति एतद् अत्र प्रश्नाः सन्ति वा अतः एतावत् पर्यन्तं किं पठितवन्तः संहिता नाम किं संहितायां सत्यां सन्धिः भवति सन्धिः भवेत् so if there has to be a sandhi there has to be samhita and we have seen kada samhita bhavati kada samhita na bhavati iti sarvam vayam drishtavantah anantaram sandhihi nama kim sandhihi nama varnavikarah nama kim आदेशः आगमः लोपः इति there are three cases of विकारः तदपि वयं दृष्टवन्तः एतावत् पर्यन्तं प्रश्नाः सन्ति वा अस्तु सुलभमेव एतद् इदानीं वयं किं कुर्मः कानिचन उदाहरणानि पश्यामः तत्र भवन्तः वदन्तु यदा संहिता अस्ति वा उत न संहिता अस्ति वा न वा इति तत्र पश्यामः एकः प्रश्नः कृपया पृच्छतु भवतः अवदत् संहितायां सत्यां सन्धि भवति or is it सन्ध्यायां सत्यां संहिता भवति अस्तु अस्तु so katanchit api vadamah so this concept of samhita sandhi is abstract but normally we say the precondition of the precondition of sandhi is samhita iti so samhitayam satyam varna vikarah bhavet tattu bhavati iti nasti it may be there iti in the context of samhita there may be sandhi iti uchyate astu atra एतद् उदाहरणम् अस्तु अभ्यासं कुर्मः एतेषु कुत्र संहिता नित्या कुत्र विकल्पः इति वदन्तु अपि च सन्धिकार्यं कीदृशम् इत्युक्ते कीदृशम् इत्युक्ते आगमः आदेशः वा लोपः इति इत्यपि वदन्तु अस्तु इदानीं सूर्या महोदय भवती आरम्भं करोतु अत्र प्रथमं नित्या संहिता नित्या अस्ति वा अपि च कीदृशं सन्धिकार्यं भवति इति वदतु कृपया संहिता नित्या अस्ति भो स्वतन्त्र पदं नास्ति तत्र योजयितुम् एव पूर्णपदं भवति वक्तुं शक्यते सन्धि अस्ति ओकारः अकारः विकारः भवति आदेशः उत्तमम् अत्र भो अति संहिता एकपदे नित्या अतः भवति इत्येव संहिता नित्या अपि च सन्धिकार्यं कीदृशम् इत्युक्ते सन्धिकार्यम् अत्र आदेशः ओकारस्य स्थाने वकारः आदेशः इति अस्तु उत्तमं धन्यवादः
अग्रे प्रश्नः अस्ति वा? प्रिया महोदय भवती वदतु अग्रिमम्। महोदय जनन् योगः अपि अत्र जनन् अपि अन्तिमरूपम् अत्र नकारस्य द्वित्वं भवति अपि च तत्र आगमः भवति। अत्र संहिता नित्या वा विकल्पः वा? अत्र नित्यम् अहं चिन्तयामि नित्यं संहिता अस्ति। अत्र अत्र चिन्तयतु जानन् अपि भवितुम्। न न प्रिया महोदय एव वदतु। अत्र there are 4 cases, 3 cases are nitya, 1 case is vikalpah. अत्र कस्मिन् सन्दर्भे पतति? एकपदे नास्ति अपि च धातु सर्गयोः नास्ति अपि च समासः अपि नास्ति ततः विकल्पेन एव अस्ति। विकल्पेन अत्र विकल्पः अस्ति। यदि वयं संहितां कारयितुं न इच्छामः, if we don't want to have संहिता, जानन् अपि इति पृथक् वक्तुं शक्नुमः अपि पृथक् अपि वक्तुं शक्नुमः। परन्तु संहितायां सत्यां जानन् अपि इति झटिति अपि वक्तुं शक्नुमः। अस्तु, उत्तमम्। विवेक्षा भवति तत् सत्यं, विवक्षा भवति। अग्रिमम् अत्र आगमः, नकार आगमः, नकारस्य आगमः भवति। अस्तु, अग्रिमं परमेश्वरन् महोदय भवान् कृपया वदतु। न श्रूयते किमपि। इदानीं श्रूयते। अत्र अरेहि अत्र लोभः अभवत्, एकारस्य लोभः अभवत्, अतः तृतीयः विकारः इति अहं चिन्तयामि। अरेहि अत्र संहिता अस्ति परन्तु विकल्पः इति अहं चिन्तयामि। सत्यं, विकल्पेन संहिता अस्ति। यदि अहम् अस्तु अत्र कथं वदामि, यदि अहं येहि नाम आगच्छतु इति अर्थः, आगच्छ इति अर्थः। हरे आगच्छ इति यदि अहं वक्तुम् इच्छामि, हरे एहि तथा वक्तुं शक्नोमि। परन्तु यदि संहिता भवति तर्हि हर एहि इति वक्तुं शक्नोमि। तत्र विकल्पः अस्ति। दीस् टू आर् टू इण्डिपेण्डेण्ट् वर्ड्स् इति अर्थः। अस्तु, उत्तमं, धन्यवादः परमेश्वरन् महोदय। अग्रिमं महोदय, किन्तु तत्र लोपः इति न, तत्र आदेशः एव। कीदृशं कार्यं, सन्धिकार्यम् आदेशः? आदेशः अत्र कार्यद्वयम् अस्ति। तत्र प्रथमम् आदेशः, तदनन्तरं लोपः भवति। परन्तु सत्यं यत् भवती वदति, आदेशः अपि अस्ति। एहि मध्यमपुरुषः खलु? प्रथमपुरुष जानाति वा किं पदम्? एति इति चिन्तयामि। एति इति चिन्तयामि। न परन्तु लोट् लकारः किल? न अस्तु, इति चिन्तितवान्। अस्तु, एहि पश्यामः। आम् आम्, आगच्छ इति अर्थः। एहि माधव, एहि केशव। So I remember there was something special about this. अस्तु, एकनिमिषम्।
अस्तु अस्तु ता मध्यमपुरुषे एहि अस्तु एहि अस्तानि अत्र अहं सम्यक् न स्मरामि क्षम्यतां परन्तु एहि अत्र एतु इत्येव अत्र किमर्थं एहि इत्युक्ते अत्र इन् गतौ गच्छ इति अर्थः तस्मात् पूर्वं आ उपसर्गः भवेत् तर्हि it becomes ehi if you add the a and e it becomes a iti aham स्मरामि परन्तु सम्यक् अपि न भवेत् अहं दृष्ट्वा वदामि परन्तु तर्हि एतु इत्येव चिन्तयामि नाम लोट्लकारस्य प्रथमपुरुषः अहं दृष्ट्वा वदामि न महोदय तत्र इहि इति भवति अनन्तरं एहि भवति लोट्लकारे मध्यमपुरुष एकवचनम् इहि इति इन् धातोः रूपम् आं महोदय सत्यं परन्तु अत्र एहि नाम कम् इति अर्थः किल यदि वयं गच्छ इति वदामः चेत् एवम् इहि परन्तु आगच्छ इति वदामः चेत् एहि इति अहं चिन्तयामि आम् आङ् पूर्वम् अस्ति अनन्तरं एहि भवति प्रायः अस्तु एवम् इति चिन्तयामि अस्तु आस्म उत्तमम् इदानीम् अग्रिमं जनेर् महोदय भवतः प्रश्नः अवगतः वा उत्तरम् अवगतं वा अवगतं धन्यवादः अस्तु अग्रिमः शैलजा महोदय भवती एव अग्रिमं करोतु अत्र गण ईशः अत्र समस्तपदमस्ति अतः संहिता नित्या सन्धिः अपि नित्यं सन्धिः नित्यः आदेशः कार्यम् आदेशः कार्यम् उत्तमम् उत्तमम् अत्र आदेशः कः अत्र आ ई स्थाने ए इति भवति अकार इकार कार्योः स्थाने एकारः आदेशः उत्तमम् उत्तमम् अत्र आदेशः वर्णयोः वर्णद्वयस्य स्थाने एकः आदेशः भवति इति अस्तु एतत् वयम् अग्रे पश्यामः अकार ईकारयोः स्थाने एकारः आदेशः भवति इति अस्तु उत्तमम् इदानीं एक संशयः अत्र गणः ईशः भिन्नभिन्न पदः अस्ति वा न यथा शैलजा महोदय उक्तवती अत्र समासः जायते there is samasa happening it is not ganaha ishah gananam अथवा गणस्य विसर्गः नास्ति विसर्गः नास्ति अत्र अतः समासः भवति संहिता नित्या भवति अस्तु उत्तमम् अग्रे एतद् इतोपि गृहकार्यम् एतद् इदानीं न कुर्मः अस्तु अस्माकं अग्रिमं किम् अहं वक्तुम् इष्टवान् इत्युक्ते एतद् कुत्र गतम् अस्तु एकनिमिषम् अस्तु इदानीं किं भवति इत्युक्ते there are some when we talk about sandhi we say इदानीं वयं किं जानीमः कार्यं जानीमः कार्यं नाम आदेशः आगमः उत लोपः उत इत्युक्ते वा उत लोपः इति कार्यत्रयं
भवेत् अग्रिमम् अस्ति there are some more technical terms in a sandhi when you talk about sandhi. What are they? Te santi atra is the perfect picture. Nimittam sthani iti. Nimittam निमित्तं स्थानी इति अत्र वयम् एतदेव स्वीकुर्मः यदि अपि यद्यपि इति विकारः अत्र आदेशः नाम किम् इकारस्य स्थाने यकारः आदेशः भवति इकारस्य स्थाने यकारः आदेशः भवति इति अत्र एतद् प्रवृत्तम् इदानीं वयं पश्यामः निमित्तं नाम किं स्थानी नाम किम् इति अत्र when a sandhi यदा सन्धिः प्रवर्तते sandhi yatra varna vikarah bhavati. So in this case yadi api becomes yadyapi. Yadi api yadyapi. इदानीम् अहं वदामि यदि सः किमपि यदि सः अत्र यद्य सः किमपि भवति वा एवं नास्ति किल न परन्तु किमर्थम् अत्रापि यदि अस्ति अत्रापि यदि अस्ति किमर्थम् अत्र सन्धिः न समानः सन्धिः न प्रवर्तते किमर्थम् अकारः निमित्तम् अस्ति अकारः भवेत् it has to be followed by an akara अस्तु not akara सः अत्र व्यञ्जनम् अस्ति अतः there is no appropriate condition for the sandhi for the adesha to happen कुत्रापि अनिष्टः ध्वनिः आगच्छति कृपया म्यूट् कुर्वन्तु there is no condition there is the appropriate condition for the sandhi to happen does not take place here even though atra sandhi karyam nama the e got replaced by ya so atrapi ikarah asti but it is not replaced by yakara kimartam the condition for sandhi is not there so what is the condition is nimittam technical term for condition is nimittam astu samanya bhashayam api nimittam nama condition eva atra there is cause iti normal संस्कृतेन अपि वयम् एतस्य उपयोगं कुर्मः निमित्तम् इत्युक्ते cause अस्तु तस्य बहवः अर्थाः सन्ति it also can mean effect किमपि तत्र क्लेशः भवति परन्तु अत्र cause अथवा condition अत्र वयं पश्यामः निमित्तं cause motive iti atra tasmin arte eva the cause or the condition or the proper situation for the sandhi to take place is the nimittam atra nimittam nama kim iti chet yadi atra vayam drishtantah yadi api iti this there are in general there can be two kinds of nimittam
एकम् उच्यते पूर्वनिमित्तम्, अपरम् उच्यते परनिमित्तम्. पूर्वनिमित्तं नाम if there has to be some varna before the varna where the karyam is happening, that is called purvanimittam. If there has to be a specific varna or set of varnas after the varna where the karyam is happening, that is called paranimittam. Atra akaraha. So in the case of this yan sandhi, yadi api yadyapi, so the adesha, the karyam happens here, the ikarasya sthane yakaraha adeshaha. We don't care what is before the ikara. Kimapi bhavet. Yadi kimapi, any letter that ends with E is okay. We don't care what is before the ikara. Parantu, we do care what is after the ikara. Ikarat param kim asti iti drashtavyam eva. Api ityatra akaraha. Ataha, if the akara is not there, then we may not be able to apply the sandhi. So this akara is called the nimittam or the condition for this sandhi, and it is a paranimittam. It is a paranimittam because it occurs after the place where the sandhi karyam is taking place. Ataha atra yadyapi ityatra yadi api अत्र अकारः यः अकारः अपि इत्यस्य आदौ अस्ति सः अकारः निमित्तम् अपि च परनिमित्तम् अस्ति न तु पूर्वनिमित्तं यन् सन्धेः पूर्वनिमित्तं नास्ति there is only a paranimittam अस्तु the another technical term is the sthani is where the substitution or the vikaraha pravartate. Yatra vikaraha pravartate tasya aksharasya nama sthani. Atra ikaraha tu sthani. Ikaraha sthani. Excuse me, Ji. Ji, excuse me. Do you share the screen now? I'm not able to see the screen. I'm seeing only you. एवं वा अन्येषां कथम् अन्ये द्रष्टुं शक्नुवन्ति वा? Yeah, we are seeing the screen. अस्तु तर्हि अस्तु एकनिमिषम् अहं किं करोमि स्टाप् शेर् कृत्वा पुनः आरम्भं करोमि. इदानीं दृश्यते वा शारदा महोदय? आम् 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 धन्यवादः. अस्तु अस्तु उत्तमम् उत्तमम् अस्तु तर्हि एवं भवति निमित्तं can be पूर्वनिमित्तं परनिमित्तं स्थानि यत्र विकारः प्रवर्तते अनन्तरं विकारः किं भवति आदेशः आगमः लोपः इति त्रयः विकल्पाः सन्ति. अत्र पश्यामः पूर्वनिमित्तं प्लस् स्थानि प्लस् परनिमित्तं प्लस् इति नास्ति तत्र they occur next to each other. स्थानि इत्यस्मिन् स्थाने किमपि कार्यं सिद्ध्यति आदेशः वा आगमः वा लोपः वा प्रवर्तते इति. इदानीं वयं पश्यामः अत्र just examples of various kinds of निमित्तं स्थानि किमपि. अत्र प्रश्नः वा? एकः प्रश्नः महोदय. सन्धिकार्यं पूर्वनिमित्तम् अपि परनिमित्तं आगन्तुं शक्नोति वा? सन्धिकार्यं for it to happen, do we need both purnimitam and paranimitam, or one is good enough? It depends on the sandhi. Some sandhis have no nimittam. Some sandhis have purva nimittam, only purva nimittam. Some sandhis have only paranimittam. Some have both. Okay. महोदय अत्र
पूर्वनिमित्तम् उपरि पञ्चमी इति लिखितं तत् सर्वम् इदानीं चिन्ता मास्तु so it is telling in the point of view of अष्टाध्यायी सूत्र वयं सूत्रद्वारा न पठामः इदानीम् इको यनचि तत्र इकः स्थाने यन् भवति अचि परे किमपि अस्ति so तत्र षष्ठी किं सप्तमी किम् इति भवति परन्तु इदानीं चिन्ता मास्तु तस्मिन् विषये so if you want to read interpret the sutras then this will help so in the sutra there are various vibhaktis for each word that will indicate whether it's a sthani or paranimittam or purvanimittam or karyam or astu karyam nasti parantu तथा भवति but Mahodaya in the yadyapi example ikaraha purvavarnaha akaraha paravarnaha when they come together the yan sandhi happens right so there has to be there e has to be there for this to happen so there is a nimittam on e too no is it not the purva nimittam the ikar because without ikarya ikaraha yan sandhi won't happen right so I don't know I'm just wondering should that be called purva nimittam or it's just sthani because it gets replaced no it is just called sthani but you are right I mean the sthani is also a necessity for the sandhi to take place but usually the nimittam is different from the sthani atra whatever yatra varna vikaraha pravartate tatra sthani iti uchyate so this ikaraha is sthani technically technical term parantu yat bhavan vadati tat satyameva the ikara is also essential for the sandhi to take place parantu vyakarana drishtya ikaraha sthani iti uchyate so the purva nimittam is a different concept it means atra dakaraha asti before the ikara before the sthani there is dakaraha does this dakaraha matter in yan sandhi not parantu other sandhis it may matter tatra dakaraha purva nimittam iti uchyate in case of yan sandhi akara is the nimittam e sthani asti atra u api bhavitum asti u e yan sandhi asti आम् सम्यक् अस्मिन् उदाहरणे अकार निमित्तम् अस्ति इकार और उकार भवितुम् अस्ति भवितुम् अर्हति इदानीं गुरु अस्ति किमपि अत्र गुर्वस्ति इति भवति अत्र उकारस्य स्थाने वकारः आगच्छति उकारस्य स्थाने वकारः अत्र उकारः स्थानी अकारः परनिमित्तम् इति उच्यते अस्तु महोदय एकः प्रश्नः कार्ये आगमः वर्णः स्थानी वा कुत्र अत्र वा आगमसमये अत्र स्थानी का अस्तु एतद् द्रष्टव्यं परन्तु अहं चिन्तयामि स्थानी अत्र एव नकारः स्थानी इति चिन्तयामि परन्तु द्रष्टव्यं the sutra may interpret the same thing differently. Oh, for based on sutram it can be different. So there are many examples. Atra astu sandhihi किम् इति कः इति अहं वक्तुं न शक्नोमि इदानीं परन्तु there are many sutras. This is an example of a पूर्वनिमित्तम् अपि च अत्र an example of a sandhi that has both पूर्वनिमित्तम् and परनिमित्तम् तत्र लोपः जायते किमपि अत्र
Sandhi kaha iti na vadami. I am not giving an example of a sandhi, just telling you there are various types of sandhis that may have purva nimittam, paranimittam. They may have both, they may have just one. Iti sarvam. Astu. Atra ekaha, there's a special case. Special case nama ekadeshah sandhihi iti uchyate. Ekadesha sandhihi. If we look at the sutras, ekaf purva parayoho iti, there is a sutra. So this introduces a class of sandhis called ekadesha sandhihi, which do not completely fall into this pattern that we have just shown. This pattern, this template of purva nimittam, sthani, paranimittam. They do not fall into this. So what do they, how do they take place? Iti chete, tatra ekadesha sandhinam krite evam bhavati. Purvam kimapi asti, param kimapi asti. Astu atra aham darshayami. There is a nimittam. Atra nimittam api asti, sthani api asti. So पूर्वं किमपि अस्ति, परं किमपि अस्ति, तयोः स्थाने there is a karyam taking place. The only karyam possible is adeshah. In this particular class of sandhis, purvam and param combine to form adesha. In the very, very beginning stages of sandhi, this is the type of sandhi we see. But it is a simplified form of a sandhi, which is more simplified than this generic template. So in the generic template, you have purva nimittam, paranimittam, sthani, and in the place of sthani, kimapi karyam prachalati, adeshaha va, agamaha va, lopaha va. Parantu, atra sthani nama kimapi nasti. There is a purva nimittam, there is a paranimittam, and tayoho madhye adeshaha bhavati. So these can also be called two sthanis. They can also be called purva nimittam, paranimittam, and in their place there is an adesha. So the classic example is the most basic sandhi, savarna dirgha sandhihi. Dirgha sandhau kim bhavati. Ekam udaharanam bhavantah vadatu. वयं गतकक्षायां किं दृष्टवन्तः, देवता आराधनम् इति वयं दृष्टवन्तः. देवताराधनम् इति भवति. अत्र आराधनम्, देवताराधनम्. अत्र आकारः आकारः अत्र पूर्वनिमित्तं परनिमित्तम् इति भवेत् अथवा स्थानी द्वयं भवेत्. You can view it either way. These are both sthanis, or this is a purvanimittam and paranimittam. Technically this is a purvanimittam and paranimittam. तयोः स्थाने एकः आदेशः भवति. आदेशः एव अत्र कार्यं भवेत्. You cannot have agamaha lopaha in this ekadesha sandhi. You can only have adesha as the karya. The adesha is the substitution of these two is again a single a. Ataha atra kim bhavati? This is savarna dirgha. Lopaha. It cannot be called as lopaha. No. Samyak. This can be viewed in multiple ways. So in the Paniniya krama, this is called adesha. You can say, okay, akarasya lopaha bhavati. Parantu atra akaraha asti iti chintayatu. Atra akaraha asti iti chintayatu. Tayoho akaraha adeshaha bhavati. Tayoho sthane. Now you cannot say it is a lopa because there is no akara for lopa. So in a general way, Panini has made it in this way. So we call it as agama. Parantu
क्षम्यताम् आदेश। परन्तु यदि इदानीं हेमा महोदय किमपि नूतनं व्याकरणं प्रणीतवती चेत् तत्र अस्तु अत्र लोपः इति नियमः भवेत्। चिन्ता न न न न तत् सम्यक् एव। देर् आर् मेनी मोर् व्याकरण दान् जस्ट् अष्टाध्यायी। वयं प्रथममेव दृष्टवन्तः। तत्र किं सरस्वती कण्ठाभरणम् इति एकम् अस्ति। तत्र द रूल्स् आर् कम्प्लीट्लि डिफ्रेण्ट् कम्पेर्ड् टु पाणिनीय व्याकरणम्। अपि च बहवः जनाः तेषाम् अभिप्रायम् अनुसृत्य नियमान् रचयन्ति। तत्र कोऽपि क्लेशः नास्ति। तत्र शुद्धम् इति किमपि नास्ति। भवती अपि कर्तुं शक्नोति एव। सो इदानीमपि वैयाकरणाः सन्ति ये तेषां स्वयं व्याकरणं प्रणयन्ति। अस्तु अस्तु अत्र एकादेशः सन्धिः इति उच्यते। एकादेशसन्धिः आर् स्वरसन्धिः। सो द स्वरसन्धिः नाम तत्र दीर्घ सवर्णदीर्घसन्धिः, वृद्धिसन्धिः, गुणसन्धिः एते सर्वे एकादेशसन्धिः इति उच्यते। परन्तु तेभ्यः विहाय अन्ये सर्वे सन्धयः तु एवं भवन्ति। दिस् इस् द टेम्प्लेट् दे फाल् अण्डर्। पूर्वनिमित्तं, स्थानि, परनिमित्तं, and in the स्थानि some किमपि कार्यं प्रचलति। आदेशः, आगमः वा लोपः। अस्तु वा? एतद् सन्धि बेसिक्स् इति चिन्तयामः। अत्र प्रश्नाः सन्ति वा? अस्तु तर्हि वयं किं कुर्मः? अग्रिमकक्षायां स्वरसन्धेः किञ्चित् पुनरवलोकनं कुर्मः। अनन्तरं विसर्गसन्धेः अपि अवलोकनं कुर्मः। पूर्वं गतवर्गे लतावर्गे वयं प्रायः पठितवन्तः। परन्तु चिन्ता नास्ति, अस्मिन् स्तरे अपि शिक्षास्तरे अपि विसर्गसन्धयः सन्ति। तदनन्तरं व्यञ्जनसन्धिः सर्वे सन्ति। परन्तु वयं बहु सूक्ष्मतया न पठामः। देर् आर् लैक् ऐ सेड् बहवः अपवादाः सन्ति। वयं तान् सर्वान् न पठामः। यान् नियमान् उपयुज्य वयं झटिति ग्रन्थं पठितुं पारयामः, तानेव नियमान् वयं पठामः। अस्तु अस्तु एतद् इदानीं समापयामः। वयं गतकक्षायाम् एकां प्रहेलिकां दृष्टवन्तः। तां प्रहेलिकाम् इदानीं पश्यामः। अस्तु इदानीं भाग्या महोदय भवती पठतु, एतां प्रहेलिकां पठतु। पूजायां किं पदं प्रोक्तं, किं वा पुरुषवाचकं, क आयुधतया ख्यातः, प्रलम्बासुरविद्विषः। पूजायां किं पदं प्रोक्तम्? ओम्। उत्तम ऊहा। एकनिमिषं। पूजायां किं पदं प्रोक्तम्? अस्तु अत्र किमपि नास्ति पदच्छेदं कर्तुम्। अत्र क आयुधतया ख्यातः इति। कः आयुधतया ख्यातः? कः आयुधतया? परशुरामः। उत्तमम् उत्तमम्। अस्तु भवती बहु सम्यक् वदति। अस्तु अत्र पूजायां किं पदं प्रोक्तम्? ओम् इति भाग्या महोदया उक्तवती। तद् सम्यक् एव। परन्तु अत्र अन्यः कोऽपि स्वरः नास्ति, अन्यः कोऽपि अक्षरः विवक्षितः। अस्तु किम् इति पश्यामः। किं वा पुरुषवाचकं। पुरुषः इत्यस्य पर्यायपदम् इति चिन्तयामः।
पुरुषः इत्यस्य पर्यायपदं किमपि पदम् अस्ति। अपि च कः अस्तु कः आयुधतया ख्यातः? परशुरामः परन्तु अत्र प्रलम्बासुर विद्विषः इत्युक्ते नाम यः तं मारयति, प्रलम्बासुरं यः मारयति सः प्रलम्बासुरविद्विषः इति। अथवा विद्विषः किमपि द्वेषः किमपि। प्रलम्बासुरं यः कः मारयति भवन्तः जानन्ति वा? कृष्णः वा बलरामः मारयति, प्रलम्बासुरं मारयति। अस्तु, बलरामस्य आयुधं किम्? हलः। उत्तमं, हलः। अस्तु, तर्हि पुरुषः अपि च ओम् इति इदानीम् अस्माकम् ऊहा। प्रथमस्य प्रश्नस्य उत्तरम् ओम्। पूजायां किं पदं प्रोक्तम्? ओम्। किं वा पुरुषवाचकम्? अस्तु, पुरुषः इत्यस्य किमपि पर्यायपदं कः? नरः। अस्तु, नरः। अस्तु, इदानीं I am not sure of the pattern of this prahelika. So there are many prahelikas we have seen. For example, atra rajnyah sambodhanam kim syat deva iti vayam drishtavantah. How do you call a raja deva? Sugrivasya ka priya tara iti. Adanaha tu kim ichanti dhanam. Artaihi kim kriyate vada. So this last question is a combination of the previous three questions. The answer to the last question, Devata Radhanam. Artaihi kim kriyate. What do the bird and the people do? They do Devata Radhanam. So this is the format of this prahelika. Parantu atra ahamapi na jnatavan. I tried to search, but I could not find any speciality of this prahelika. So there are three answers, and when you combine the three answers, there is another word that is formed which also makes sense. But that word tasya apicha anaya prahelikaya kaha sambandhaha iti aham na janam. I don't know. I could not find out what the relation between the answer and this prahelika is. Maybe पुस्तके अपि किमपि न दत्तम् आसीत्, अतः अहं सम्यक् न जानामि। अस्तु, अत्र किम् इति वदामि। and this very difficult to guess without context. मन्त्रेषु इदानीं मन्त्रेषु अथवा श्लोकेषु स्वस्ति इति उच्यते। भवन्तः जानन्ति स्वस्ति इत्युक्ते सु अस्ति, स्वस्ति प्रजाभ्याम्। आम् आम्, तथा एव इदानीं स्वागतम् इति किमपि स्वीकुर्मः चेत् सु आगतम्। सु इत्यस्य तात्पर्यं किं तत्र भद्रं दर्शयति। इट् डिनोट्स् ऑस्पिशियसनेस इति वदामः सु इति। अतः अत्र सु इत्येव उत्तरं। पूजायां किं पदं प्रोक्तं नाम सु इति प्रोक्तम् इति वदन्ति अस्मिन् सन्दर्भे। अस्तु, ओमपि सम्यक् एव। पुरुष विवक्षितम्। आम्, उत्तमं। किं वा पुरुषवाचकम्? अत्र पुरुषः, नरः, अपि च ना इत्यपि एकः शब्दः अस्ति यस्य अर्थः पुरुषः।
अस्तु अत्र न वा अस्तु नाः इति चिन्तयामि अस्तु अहं सम्यक् अत्र न पश्यामि so there is a I mean this word na aham purvam drishtavan I don't know how it is formed or what the pratipadikam is but this also means naraha iti artha asti etasya shabdasya api cha halaha इत्यस्य महोदय तत्र नृ इति प्रातिपदिकं न इति प्रथमा एकवचनं नृ इति प्रातिपदिकं नृकारान्तः उत्तमं नरौ नरः नरौ नरः उत्तमम् अस्तु अस्तु नृ इति प्रातिपदिकम् उत्तमं धन्यवादः अपि च हलः हलः इत्यस्य पर्यायपदमस्ति सीरः इति किमपि अस्ति सीरः नाम हलः अस्तु अत्र एतत् सर्वम् आहत्य सुनासीरः इति उच्यते अत्र पश्यन्तु सुनासीरः is a name of Indrah. Indrah नाम सुनासीरः इति अस्तु so I think we are lacking some context to make sense of this Prahelika परन्तु अत्र पश्यन्तु अहम् उक्तवान् गतकक्षायाम् अहम् उक्तवान् अत्र अमरकोशः नाम किमपि अस्ति तत्र thesaurus इव प्रत्येकं शब्दस्य बहवः पर्याय शब्दाः उच्यन्ते अत्र यदि वयं पश्यामः बलराम इति अस्ति अत्र हलायुधः अपि अस्ति अत्र सीरपाणिः इति अस्ति सीरपाणिः यः हलं धरति इति अर्थः सीरः हलः इति तस्य सीरं पाणौ यस्य सः सीरपाणिः अस्तु अस्तु उत्तमम् अनन्तरं सुनासीरः इति उच्यते I don't know if Sunasira can also be an answer to each of these questions. Pujayam kim pradam proktam. I don't think we say Indra's name in every puja. अतः सम्यक् न जानामि परन्तु किमपि तथा भवति अहं सम्यक् न जानामि The Sunasirah is a synonym for Indra तदपि अत्र उच्यते in fact one of the first Sunasirah इति अत्र इन्द्रः मरुत्वान् मघवान् बिडौजः पाकशासनः इति तस्य बहूनि नामानि सन्ति तेषां सुनासीरः इति एकः नाम अस्ति सुनासीरः मीन्स् इन्द्र पुनः अहं किम् इति न जानामि किमर्थं सुनासीरः अस्यां प्रहेलिकायाम् आगच्छति तत्र कः सम्बन्धः इति न जानामि परन्तु अस्माकं पुस्तके अपि एतदेव दत्तमस्ति सुनासीरः इति इस् द आन्सर् टु दिस् सु प्लस् नृ तस्य प्रथम एकवचनं न सीरः अतः सुनासीरः इति अस्तु एतदेव वक्तुं शक्नोमि यदि भवन्तः एतस्य एतम् अन्विष्य किमपि नूतनं विषयं पश्यन्ति चेत् कृपया वदन्तु किमर्थम् अत्र प्रहेलिका एवम् अस्ति तत्र सूक्ष्म अर्थः अस्ति वा यत् वयं न जानीमः कृपया दृष्ट्वा वदन्तु अहम् अन्विष्टवान् परन्तु किमपि न प्राप्तवान् अस्तु
अस्तु, इदानीं समयः जातः, वयम् अत्र स्थगयामः, परन्तु पुनरवलोकनं किञ्चित् कुर्मः। संहिता नाम किम् इति वयं ज्ञातवन्तः। अनन्तरं सन्धिकार्यं नाम किं, सन्धिः नाम किं, सन्धिः नाम यत्र वर्णविकारः भवति सन्धिः इति उच्यते। विकारः कति विधाः विकाराः सन्ति इति चेत् त्रिधाः। अत्र आदेशः, आगमः, लोपः इति त्रिविधाः भवन्ति। अस्तु, अनन्तरं किं दृष्टवन्तः? अत्र स्थानी नाम किं, निमित्तं नाम किं। स्थानी नाम यत्र वर्णविकारः भवति सः स्थानी इति उच्यते। निमित्तम् इत्युक्ते यः वर्णः भवेत् तस्मिन् सन्दर्भे एव वयं सन्धिं कर्तुं शक्नुमः। निमित्तं पूर्वनिमित्तं वा भवतु, परनिमित्तं वा भवतु इति वयं ज्ञातवन्तः। अनन्तरं अन्ते वयं एतद् एकादेशसन्धिः इत्यस्य अपि उदाहरणानि दृष्टवन्तः। एकादेशः मीन्स् there is only one adesha. There is a purvanimitam paranimitam. Whether you call it two sthanis or purvanimitam paranimitam, tatra chinta nasti. But the adesha is the only thing that takes place. Devataradanam iti vayam drishtavantah. Astu. Eteshu vishayeshu prashnaha santi va. This is the basis for the sandhi. Vayam agrimeshu vargeshu abhyasan kurmah. अस्तु, तर्हि मङ्गलश्लोकम् उक्त्वा वयं विरमामः। तदनन्तरं प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु। अस्तु, मङ्गलश्लोकं वदामि इदानीम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। अस्तु, सर्वेभ्यः स्वागतं, धन्यवादाः। वयम् अग्रिमे सप्ताहे मिलामः। शुभरात्रिः अथवा शुभदिनं। धन्यवादः। धन्यवादः। धन्यवादाः। धन्यवादाः। अस्तु, प्रश्नाः न सन्ति चेत् वयं स्थगयामः, मिलामः।